श्री हरिकृष्ण महाराज प्रभो धर्म भक्ति वासुदेव प्रभो लक्ष्मी नारायण देव प्रभो पुराण प्रिया श्रीमद्भागवत सेवा भागवतांतर्गत नारायण कवच सेवा अवधारय गौतांग्रिपाणि राजम्या अथ श्रीमद्भागवत पुराणस्थ श्रीनारायण कवचम् श्री विश्वरूपवाच गौतांग्रिपाणि राजम्या समवेत्रोदमुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाक्यतशुचिः नारायणमयं वर्णः सन्नह्येत्वयागते पादयोर्जानुनोरुर्गोरुदरे यद्यथोरसे मुखे शिरस्यानुपूर्व्यादोङ्कारादेन विन्यसे ॐ नमो नारायणाय विपर्ययमथापि वा ॐ हरिर्विदध्यान् मम सर्वरक्षाम्यस्ताङ्घ्रिपद्मः पदकेन्द्रभूत् करारिचर्मासिकदेषु चापोपाशान्तदानोष्टगुणोष्टबाहुः छलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवाहनो व्यात्रिविक्रमखेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहोऽसुरयूथपालिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतं शुगर्भाः रक्षध्वसोमाध्वनियज्ञकल्पस्वदंशयोन्नीतलरोगदाः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्रहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद्वयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् गुर्वो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् वाद्वपथ्यात् द्वन्द्वाद्भयात् ऋषभो निर्जितात्मा यज्ञस्य लोकादवताज्जनान्तात् बलो गणाक्रोधोषादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किर्कले कालमलात् प्रपातु धर्मावनायोर्कृतावतारः मां केशवो गदया भ्रातरव्यात् गोविन्दासङ्गवमात्मवेणुः नारायणः प्राणोदात्तशक्तिर्मध्यन्दिने विष्णुर्वेन्द्रपाणिः देवोपदाह्ने मधुगोग्रधन्वा सायन्द्रितामावतु माधवो मां दोषे ऋषिकेशवतार्धरात्रे निशीथे कोवतु पद्मनाभः श्रीवत्सधामा पररात्रैषः प्रत्यूषैषोऽसितरोचनार्दनः दामोदरो व्यादं सन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलदिग्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तम् दन्दग्भिदन्त्यग्निसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यति तप्रियासि ऊष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयालिं संयापदानप्रमथप्रेतमातृ पिशाचविप्रग्रहघोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं दिग्मधारासि वरारिसैन्यं ईशप्रयुक्तो मम चिन्ति चिन्ति चक्षुंसि चर्मैच्छतचन्द्रछादयद्विषामगोनां विदीक्षु दीक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन सुतेन साग्रस्तसमस्तकलजाः इति श्रीनारायणकवचं गुरुलक्ष्मीनारायणदेवनी जय। अथ श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। श्रीभगवानुवाच यस्य वर्णानि यः संवेद स वेदवित् अधश्चोर्ध्वं प्रसितास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं प्रसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तः प्रसुता पुराणी
निर्माणमोहाचितसंविदोषा अत्यात्मनित्याविनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञे गच्छन्त्यमूढाः पदमव्ययम् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चानुपुत्रामतीश्वरः गृहीत्वैतानि संयाति वायुरगन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं वापि भुञ्जानं वा गुणान्वितं विमुढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मनं स्थितः यदन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसूर्याग्नौ तत्तेजो विद्धि मामकम् मामाविश्य च भूतानि धारयाम्यहमोजसा पृष्ठामि चौषधीः सर्वाः सोमा भूत्वा अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतिदोहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। થાય છે ત્યારે તે ભાવે યુક્ત થતા ઉપજે છે અને કેટલાક સાધારણ જીવ છે તે તો દેવી અને આસુરીને સંગે કરીને દેવી અને આસુરી થાય છે અને કેટલાક દેવી અને આસુરી જીવ છે તે તો જેવા જેવા કર્મ કરતા જાય છે તેવા તેવા ભાવને પામતા જાય છે અને જે આસુરી ભાવ અને દૈવી ભાવ એનો મુખ્ય હેતુ તો સત્પુરુષનો કોપ અને અનુગ્રહ છે કે જેમ જય વિજય ભગવાનના પાર્ષદ હતા પણ સત્પુરુષ જે શંકાદિત્યનો દ્રોહ કર્યો તો આસુર ભાવને પામ્યા અને પ્રહલાદજી દૈત્ય હતા પણ નારદજીનો ઉપદેશ ગ્રહણ કર્યો તો પરમ ભાગવત સંત કહેવાયા માટે દેવી ભાવ અને આસુરી ભાવનો મુખ્ય હેતુ તો સત્પુરુષનો રાજીપો અને કોપ છે કે જે ઉપર મોટા પુરુષ કોપ કરે એ જીવ આસુરી થઈ જાય છે અને જે ઉપર મોટા પુરુષ રાજી થાય તે જીવ દૈવી થઈ જાય છે એ વિના દૈવી અને આસુરી ભાવનું બીજું કારણ નથી માટે જેને પોતાના કલ્યાણને ઈચ્છવું તેણે ભગવાનના ભક્તનો દ્રોહ ન કરવો અને જે રીતે ભગવાનના ભક્ત રાજી થાય એમ કરવું ઇતિ વચનામૃતનું 15મું વચનામૃત જે તે થયું
तोरा मोरा तोरा मोर जिया घनश्याम प्यारे तोरा मोर जिया समरत प्यारे तोरा मोर जिया तोरा मोर जिया हो तोरा मोर जिया समरत प्यारे तोरा मोर जिया तुम जुर हते मोरे जिया में जैसे काज में कंचन रे काज में कंचन रे हो तुम जुरहत मोरे जिए राम जैसे काज में कंचन रे घनश्याम प्यारे काज में कंचन रे समरत प्यारे तोरा मोरा जिया घनश्याम प्यारे तोरा मोरा जिया तू मेरे स्वामी तेरी चरण की ये चल मिलते कर प्यारे ये चल मिलते तुम मेरे स्वामी में तेरी चरण की यही अचल मेरी पे घनश्याम प्यारे यही अचल मेरी पे समरत तोरा मोरा जिया कर प्यारे दूरन रहोगी मेरे घनश्याम प्यारे
सकल मुनि मनो निवासमूर्ते नागवाद्य प्रिया नागवाद्य सेवा आश्रावया Hare